अथ सकायस्थलम् परस्य यातनुर्ज्ञेया परस्य यातनुर्ज्ञेया देहकर्माभिमानिनः देहकर्माभिमानिनः तया सकायो लोकोऽयम् तया स कायो तदात्मत्वनिरूपणात् तदात्मत्वनिरूपणात् कायं विना समस्तानां कायं विना समस्तानाम् न क्रिया न च भावना न क्रिया च भावना न ज्ञानं यत्ततो योगी न ज्ञानं यत्ततो योगी कायवानेव सञ्चरेत् कायवानेव सञ्चरे शिवैकज्ञानयुक्तस्य शिवैकज्ञानयुक्तस्य योगिनोऽपि महात्मनः योगिनोऽपि महात्मनः काययोगेन सिद्ध्यन्ति काययोगेन सिद्ध्यन्ति भोगमोक्षादयः सदा भोगमोक्षादयः सदा काष्ठं विनायता यथा वह्निः काष्ठं विनायता यथा वह्निः जायतेन प्रकाशवान् जायतेन प्रकाशवान् मूर्तिं विना तथा योगी मूर्तिं विना तथा योगी नात्मतत्त्व प्रकाशवान् नात्मतत्त्वप्रकाशवान् मूर्त्यात्मनैव देवस्य मूर्त्यात्मनैव देवस्य यथा पूज्यत्वकल्पना यथा पूज्यत्वकल्पना तथा देहात्मनैवास्य तथा देहात्मनैवास्य पूज्यत्वं परयोगिनः पूज्यत्वं परयोगिनः निष्कलो हि महादेवः निष्कलो हि महादेवः परिपूर्णः सदा शिवः परिपूर्णः सदाशिवः जगत् ृष्ट्यादि संसिद्ध्यै जगसृष्ट्यादि मूर्तिमानेव भासते मूर्तिमानेव भासते ब्रह्माद्या देवता सर्वाः ब्रह्माद्या देवता सर्वाः मुनयोपि मुमुक्षवः मुनयोऽपि मुमुक्षवः कायवन्तो हि कुर्वन्ति कायवन्तो हि कुर्वन्ति तपः सर्वार्थसाधकम् तपः सर्वार्थसाधकम् तपो हि मूलम् सर्वा तपो हि मूलम् सर्वासा सिद्धीनां यज्जगत्रये सिद्धीनां यज्जगत्रये तपस्तत्काय मूलम् हि तपस्तत्काय हि तस्मात् कायम् न सन्त्यजेत् तस्मात् कायम् न सन्त्यजेत् इति सकायस्थलम्